निःस्पृहः सर्वकामेभ्यो युक्तः युज्यते तथा यथा दीपो निवसन्तस्थो नेङ्गते सोपमा स्मृता योगिनो यतचित्तस्य युज्यतो योगमात्मनः यत्रो परमते चित्तं निरुद्धं योगसेवया यत्र चैवात्मनात्मानं पश्यन् आत्मनि तुष्यति सुखमात्यन्तिकं यत्यद् बुद्धिग्राह्यमतीन्द्रियं हा संता द्यायचे ना सुखमात्यन्तिकं यत्यद् बुद्धिग्राह्यमतीन्द्रियं व्यक्ति यत्र न चैवायं स्थित चलति तत्त्वतः यं लब्ध्वा चापरं लाभं मन्यते नाधिकं ततः यस्मिन् स्थितो न दुःखेन गुरुणापि विचाल्यते तं विद्या दुःखसंयोग वियोगं योगसंज्ञितम् स निश्चयेन योक्तव्यो योगो निर्विण्णचेतसा संकल्पप्रभवान् कामान् त्यक्ता सर्वान् शेषतः मनस्सैवेन्द्रियग्रामं विनियम्य समन्ततः शनैः-शनैरूपरमेत् बुद्धया धृतिगृहीतया आत्मसंस्थानमनः कृत्वा न किञ्चित् अपि चिन्तयेत् वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुं गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरा गुरुर्साक्षात् परब्रह्म तस्मै